गोलोकयेहरिषदखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाजनसुरविभक्तिविलोचनेन शान्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कराणि अनेन दृष्टान् नानावतारमकरोतु वनेषु किन्तु कृष्णः स्वयं समभवत् परमपुमानो गोविन्दमादिपुरुषं तमहं भजामि यस्याप्रभाप्रभवरोचनकण्ठकोटि कोटिशेषवसुनानि विभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं मायायस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायमाना सत्त्वाबलं विफलसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसत्मदया मनस्सु यं प्राणिना प्रतिफलं स्मरणानुपेत्य लीलायते नमुपनानि जयन्तरस्मं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनामि तलेशतस्य देहि महेश हरितामसुतेषु तेषु ते ते प्रभवानि त्रयाणि विनाशनेन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेक सा एव यस्य भुवनानि निवर्तितुम्